ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य संज्ञाप्रकरणे वयं वर्तामहे। अस्य प्रकरणस्य तावत् 38 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः वृद्ध्रादैच् इति सूत्रम् आदाय पाणिन्यष्टकस्य प्रथमं च यत् सूत्रं भवति तत्सूत्रम् आदाय विशिष्टः विचारः क्रियमाणः अस्ति। गतपाठे अस्माभिः विचारितं यत् वृद्धिरादैच् इति सूत्रम् अष्टाध्याय्यां प्रथमं सूत्रं भवति। अतः कौमुद्यामपि प्रथमतया एव तत् सूत्रं कुतः न उपात्तम्, अपि च तत्र कारणानि यानि उक्तानि, नाम इतः पूर्वं ग्रहणकशास्त्रतपरशास्त्रादीनां ज्ञानम् अपेक्षितम् आसीत्, अतः तानि शास्त्राणि आदौ उपन्यस्तानि। अतः वृद्धिरादैच् इत्यत्र अत्र आगत्य इदानीम् उपन्यस्यते। तत्र च सूत्रकारक्रमस्य अपि महत्त्वविषये अस्माभिः चर्चा कृता। प्राचीनक्रमस्य महत्त्वस्य अपि च एवं प्रक्रियाक्रमस्य महत्त्वस्य उभयतः अपि अस्माभिः काचित् चर्चा गतपाठे कृता। ततः परं वृद्धिरादैच् इत्यत्र आदैच् इत्यस्मिन् पदे द्वन्द्वात् चुदशहान्तात् समाहारे इत्यनेन सूत्रेण समासान्तप्रत्ययः प्राप्तः अपि न भवति, प्राप्तः अपि न विधीयते। न विधीयते सूत्रकारेण इति कृत्वा एव तत्र कश्चन सिद्धान्तः अस्माभिः ज्ञातः भवति यत् समासान्तप्रत्ययानां तत्र अनित्यत्वं भवति इति। ततः च परं वृद्धिरादैच् इत्यत्र पदान्तत्वात् चोः कुः इत्यनेन सूत्रेण कुत्वं न भवति। कुतः? यतः अयस्मयादिगणे आदैच् इत्यस्य शब्दस्य पाठं कृत्वा वयम् अथवा पदस्य पाठं कृत्वा वयं तस्य भसंज्ञां सम्पादयामः। भसंज्ञा च पदसंज्ञायाः बाधिका भवति। पदसंज्ञाश्रितञ्च तत्र कुत्वकार्यं भवति, यच्च चोः कुः इत्यनेन विधीयते। एवं तर्हि तस्य पदत्वम् एव न स्थितं। भत्वं यदि आयातं तर्हि भत्वे सति पदत्वाभावे तत्र कुत्वमपि वार्यते। परन्तु तत्र अग्रे एव काचित् इतोपि जिज्ञासा उत्थापिता अस्ति व्याख्यात्रा। एवं तर्हि संहितापाठः यदा क्रियते सूत्राणां, यतः संहितात्वेनपि पाठः दृश्यते वृद्धिरादैजदेङ्, तदा वृद्धिरादैच् इत्यत्र विहितस्य इत्यत्र वर्तमानस्य च इति वर्णस्य, नाम पदस्य अन्ते द्वन्द्वघटित आदैच् इति पदस्य अन्ते द्वन्द्वघटितस्य आदैच् इति पदस्य अन्ते च इति वर्णः यः वर्तते तस्य च वर्णस्य जष्ट्वं खलु क्रियते। तच्च जष्ट्वं पदान्तत्वाश्रितं किल। यथा झलान् जशोन्ते, नाम पदस्य अन्ते विद्यमानः यः झल् तस्य स्थाने जश् इति आदेशो भवति इति खलु उच्यते। तर्हि कथं तत्र क्वचित् भवन्तः पदत्वं स्वीकुर्वन्ति, क्वचित् भवन्तः पदत्वस्य बाधः भत्वेन स्वीकुर्वन्ति। अतः इदमित्थन्तया कः सिद्धान्तः भोः इति चेत् एतादृशजिज्ञासायां जातायां, नाम तत्र कुत्वसन्दर्भे तु अस्माभिः तस्य भत्वं स्वीकृत्य कुत्वं निवारितम्। अतः वृद्धिरादैक् इति सूत्रं न जातं। तत्र संहितापाठे पदत्वाश्रितं जष्ट्वम् अपेक्षितमिति कृत्वा तस्य पदत्वं स्वीकृत्य अस्माभिः जष्ट्वं कृतं, चकारस्य जकारः कृतः, वृद्धिरादैजदेङ् इति पाठः साधितः।
इति चेत् तत् कथं सम्भवम् इति चेत् नाम तस्य नाम उभयथा अपि नाम क्वचित् पदसंज्ञा क्वचित् भसंज्ञा इति कार्यद्वयमपि कथं दृश्यमानं वर्तते इति चेत् तत्र कश्चन नियमः अयस्मयादीनि छन्दसि इति सूत्रे एव वार्तिकम् एकं पठ्यते किं वार्तिकम् उभयसंज्ञान्यपि छन्दसि इति उभयसंज्ञान्यपि छन्दसि दृश्यन्ते इति किञ्चन वचनं किञ्चन वार्तिकं तत्र पठ्यते नाम छन्दसि संज्ञाद्वयम् अपि दृश्यते पदसंज्ञा अपि भवति भसंज्ञा अपि भवति इति तत्र वयं लक्ष्यं दृष्ट्वा पदसंज्ञां पश्यामः लक्ष्यम् एव दृष्ट्वा भसंज्ञाम् अपि पश्यामः इति एवं खलु तर्हि अस्तु अतः अस्माभिः तत्र आदैच् इत्यत्र प्रयोगः आदैच् इति दृष्टः अतः तत्साधनाय तत्र भसंज्ञया पदसंज्ञायाः बाधः कृतः अथवा पदसंज्ञा अपि अस्ति तत्र भसंज्ञा अपि अस्ति पदसंज्ञाम् आदाय तत्र तस्य पदत्वं नाम आदैच् इति एकं पदं वर्तते इति व्यवहारः क्रियते यतः अपदन्न प्रयुञ्जीत इत्यपि ऋषिभिः एव अस्माकं कृते निर्दिश्यते भाष्यकारेण उच्यते अपदस्य प्रयोगः न कर्तव्यः परिनिष्ठितस्य पदस्य एव तत्र प्रयोगः कर्तव्यः नाम असाधुप्रयोगः न कर्तव्यः इति अतः तत्र वयं पदत्वमपि तस्य भवति परन्तु भत्वस्य किं फलं भत्वस्य फलं वर्तते पदत्वम् आश्रित्य कुत्वस्य प्राप्तेः बाधः कुत्वसन्दर्भे एव पदत्वं न तिष्ठति तत्र अन्यथा पदत्वं तु तस्य अस्ति एव अतः एव उच्यते उभयसंज्ञान्यपि नाम अयस्मयादिगणे ये शब्दाः पठिताः तेषां संज्ञाद्वयमपि भवति इत्यर्थः पदसंज्ञा अपि भवति भसंज्ञा अपि भवति प्रयोजनम् आश्रित्य तत्तत् संज्ञायाः आश्रयः स्वीक्रियते इति सिद्धान्तः समीचीनं तर्हि अत्र उच्यते भोः इदं तु छन्दसि खलु उभयसंज्ञान्यपि छन्दसि दृश्यन्ते इति नाम वेदे संज्ञाद्वयापन्नानि अपि दृश्यन्ते कानि अयस्मयादीनि इति तर्हि वृद्धिरादैच् इत्यादीनि अथवा वृद्धिरादै जदेङ् इत्यादीनि तु छन्दस्त्वं न भजन्ते खलु नाम वेदत्वं न भजन्ते खलु चतुर्वेदत्वेन क्व एतेषां परिगणनम् इति चेत् कथयति छन्दोवत् सूत्राणि भवन्ति इति छान्दसविधीनां सूत्रेषु अपि प्रवृत्तेः नाम वेदार्थं ये विधयः तत्र उक्ताः वर्तन्ते एवं खलु नाम वेदे विहितानां शब्दानां साधनाय ये विधयः तावत् तत्र उक्ताः वर्तन्ते तेषां विधीनां सूत्रेषु अपि प्रवृत्तिः भवति इत्यर्थः छन्दो नाम उभयसंज्ञान्यपि छन्दसि नाम अयस्मयादीनि छन्दसि इति यः प्रयोगः इति यः गणः कृतः आकृतिगणः तत्र पठिताः शब्दाः तत्र छन्दसि व्यवह्रियमाणाः शब्दाः पदसंज्ञकाः अपि भवन्ति भसंज्ञकाः अपि भवन्ति इति योऽयन्नियमः कृतः सः अयन्नियमः तत्र सूत्राणां विषये अपि प्रवर्तते यतः सूत्रेषु छन्दोवत्त्वं व्यवह्रियते नाम वेदवत् इमानि सूत्राणि भवन्ति इति अतः वेदे उक्ता शब्दव्यवस्था सूत्रेषु अपि व्यवह्रियते इति विषयः गतपाठे तत्र उक्तः आसीत् मया अयस्मयादीनि छन्दसि इत्येतद्विषये एवञ्च वयम् इतः आरभ्य कुतः आरभ्य छन्दोवत् सूत्राणि भवन्ति इत्यतः आरभ्य संज्ञाप्रकरणस्य 39 प्रवेशं कृतवन्तः स्मः अस्तु तर्हि किं कथयति नाम सूत्रेषु अपि प्रवृत्तिः भवति सूत्रेषु अपि अस्य प्रवर्तनं जायते इत्यर्थः समीचीनम् अतः अत्र वृद्धिरादैजदेङ् इति संहितापाठे तत्र पदान्तत्वाश्रितं यज्जष्त्वं वर्तते तज्जष्ट्वविधानाय तस्य पदत्वं स्वीक्रियते पदसंज्ञा अपि स्वीक्रियते इति कथयति अग्रे न चैवम् अपि पदत्वात् कुत्वं भत्वात् जष्ट्वाभावश्च कुतः न स्यादिति वाच्यम् इति एवं खलु नाम तत्र
वृद्धिरादैजदेङ् इत्यत्र पदत्वम् अस्ति खलु, नाम संज्ञाद्वयमपि अस्ति, तर्हि पदत्वात् कुत्वम् आदौ कुर्वन्तु। समीचीनं। कुत्वं कृतं किं लप्स्यते तर्हि? कुत्वानन्तरं संहितापाठे अपि कुत्वानन्तरं का स्थितिः लप्स्यते? वृद्धिरादैक् अदेङ् कथयति, नाम संज्ञाद्वयमपि भवति खलु, अतः कुत्वम् आदौ कुर्वन्तु। कुत्वं कृत्वा अग्रे कथयति भत्वात् जष्ट्वाभावश्च कुतः न स्यात्, अतः तत्र भत्वं कृत्वा जष्ट्वाभावं प्रतिपादयन्तु। अथवा एवं कुतः न क्रियते? तथा चेत् संहितापाठः वृद्धिरादैजदेङ् इति न शोष्यते, परन्तु संहितापाठस्य श्रवणं तर्हि कथं भविष्यति? वृद्धिरादैकदेङ् ककारः तत्र अस्माभिः शोष्यते, वृद्धिरादैकदेङ् इति। यतः पदत्वात् कुत्वं, यथा संज्ञाद्वयमपि भवति इति खलु उच्यमानं वर्तते, अतः पदत्वात् तत्र कुत्वं कुर्वन्तु, कुत्वानन्तरं भत्वात् तत्र जष्ट्वाभावं प्रतिपादयन्तु। अतः एवं रीत्या कुतः न उच्यते? एवमपि खलु कर्तुं शक्यते इत्येतत् सत्यं भवता उक्तं, परन्तु तत्र इतोपि कश्चन न्यायः वर्तते। कः न्यायः? छन्दसि दृष्टानुविधिः अथवा दृष्टानुविधिः छन्दसि भवति इति वचनादित्यलम् इत्यपि कश्चन न्यायः, काचित् परिभाषा, शास्त्रसम्मतः कश्चन नियमः वर्तते। छन्दसि दृष्टानुविधिः, छन्दसि यथा प्रयोगः दृश्यते तद्वत् विधिः भवति, यः कोऽपि विधिः। अस्माकं विधिः किमपि अन्यत् वदन् अस्ति, परन्तु वेदे तु प्रयोगः किञ्चित् अन्यथा वर्तते, तर्हि अस्माकं विधेः तत्र प्रवर्तनं न भविष्यति। परन्तु वेदे प्रयुक्तस्य प्रयोगस्य साधनाय अस्माभिः अस्माकं विधौ परिवर्तनं कर्तव्यं भवति इति अस्ति सिद्धान्तः। यतः वेदादूर्ध्वं यत्किमपि नास्ति, पाणिनिर्वा भवतु, पाणिनेः व्याकरणं वा भवतु, यत्किमपि वा भवतु, तत्र यथा छन्दसि प्रयोगाः दृष्टाः वर्तन्ते तान् प्रयोगान् दृष्ट्वा अत्र अनुविधिः क्रियते, नाम दृष्टानाम् अनुविधिः अत्र भवति। दृष्टाः नाम दृष्टाः प्रयोगाः ये ऋषिभिः तत्र ईश्वरस्य अनुकम्पया स्व अन्तःकरणेन दृष्टाः सन्ति वैदिकाः शब्दाः, तेषां वैदिकानां शब्दानां साधनाय अस्माकम् एषः अनुविधिः क्रियते। नाम अस्माकं यः विधिः वर्तते सः विधिः तत्र गत्वा अपेक्षितं चेत् परिवर्तितं भवति, यदि तथैव प्रयोगः अपेक्षितः तर्हि तथैव सः विधिः परिगण्यते, अथवा वैदिकप्रयोगानुसारम् अस्माकं तत्र विधिः भवति। अतः अस्माकम् एते अपि विधयः तत्र अनुविधित्वं भजन्ते, नाम प्रयोगः यथा वर्तते तद्वद् एतेषां तत्र अनुसरणम् अथवा प्रवर्तनं भवति। एवमेव संहितापाठे, नाम सूत्रस्य संहितापाठे वृद्धिरादैजदेङ् इति जष्ट्वं तत्र दृश्यमानं वर्तते। अतः तज्जष्ट्वाय अस्माभिः तत्र अपेक्षानुसारमेव पदसंज्ञा अपि च अपेक्षानुसारमेव भसंज्ञया कार्यं ग्राह्यम् इत्यर्थः। समीचीनं। कथयति इति वचनादित्यलं, नाम इति अस्मिन् विचारे इदानीम् अलम् इति, नाम अलम् अनेन विचारेण इति अर्थः। अग्रे किं कथयति? आच्च ऐच्च इति इतरेतरयोगद्वन्द्वो वा? एतावत्पर्यन्तं तु अस्माभिः यः विचारः तत्र विहितः तस्मिन् विचारे समाहारद्वन्द्वः आश्रितः, नाम समाहारद्वन्द्वम् आदाय विचाराः कृताः। अपरः अपि अत्र कश्चन विचारः उपस्थाप्यते, भोः इतरेतरयोगद्वन्द्वोपि अत्र स्वीकर्तुं शक्यते, परन्तु आच्च ऐच्च इति इतरेतरयोगद्वन्द्वः स्वीकृतः यदि, तर्हि रामश्च कृष्णश्च रामकृष्णौ इतरेतरयोगद्वन्द्वः यदा स्वीक्रियते तदा द्विवचनत्वं तत्र भवति। यदि द्वौ पदार्थौ स्तः,
बहवः सन्ति तर्हि तु बहुवचनं भवति। रामश्च कृष्णश्च घनश्यामश्च रामकृष्णघनश्यामाः इति भवति। परन्तु इतरेतरयोगद्वन्द्वः यदि स्वीकृतः तर्हि तु द्विवचनान्ततया श्रवणं भवेत् खलु पदस्य। अतः रामश्च कृष्णश्च रामकृष्णौ इतिवत् आत् च ऐत् च इति आत् च ऐच् च इत्यत्र आदैचौ इति भवेत् खलु, परन्तु सूत्रं तु तथा न श्रूयते। अतः कथम् अत्र इतरेतरयोगद्वन्द्वः स्वीकर्तुं शक्यते इति चेत् अग्रे कथयति। तथा सति नाम यदि अत्र इतरेतरयोगद्वन्द्वः स्वीक्रियते तर्हि इतरेतरयोगद्वन्द्वे स्वीकृते सौत्रम् एकवचनं। तर्हि अत्र एकवचनं यद् वर्तते तद् सौत्रम् अस्ति इति अवगन्तव्यं। सौत्रं नाम सूत्रे यथा ऋषिणा व्यवहृतं तद्वदेव तद् अङ्गीकार्यम् अथवा आर्षत्वं तस्य अङ्गीकर्तव्यम् इति। समीचीनम्। अग्रे कथयति। एतादृशः एव विचारः साक्षात् अस्माभिः ऊकालोज्झ्रस्व दीर्घप्लुतः इत्यत्रापि कृतः आसीत्। भवन्तः तत्र गत्वा अधुना एकवारम् इतोपि पश्यन्ति, सः विचारः अपि इतोपि दृढः भविष्यति, अत्रत्यः विचारः अपि स्पष्टः भविष्यति। भवतु नाम। अग्रे कथयति। आचार्यपारम्पर्योपदेशसिद्धसंज्ञाधिकारात् संज्ञा इति लभ्यते इति। नाम आचार्यस्य यः वर्तते उपदेशः कीदृशः पारम्पर्यः उपदेशः वर्तते। नाम परम्परया एतावत्पर्यन्तम् अस्माकं कृते यः उपदेशः लब्धः वर्तते। अतः आचार्यस्य पारम्पर्य उपदेशसिद्धसंज्ञाधिकारात्। अतः उपदेशेन आचार्यस्य उपदेशेन तत्र सिद्धः वर्तते कः एषः संज्ञाधिकारः इति। वृद्धिरादैच् अदेङ्गुणः इको गुणवृद्धिः न धातुरुपार्थात् धीवेविटां हलोनन्तरः संयोगः तदनन्तरं तुल्यास्य प्रथमं सवर्णम् इत्यादयः संज्ञाः अत्र पठिताः वर्तन्ते खलु। नाम इमाः संज्ञाः एव सन्ति, संज्ञासूत्राणि वर्तन्ते इमानि इति कृत्वा नाम अत्र पृथक्तया वृद्धिः इति संज्ञा भवति इति नोक्तम्, अथवा गुणः इति संज्ञा भवति इति नोक्तम्। परन्तु पारम्पर्योपदेशात् एतेषां संज्ञा इति व्यवहारः अस्माकं कृते लब्धः वर्तते। अतः वृद्धिः काचित् संज्ञा। नाम आचार्येण स्वशिष्येभ्यः एतस्य व्यवहारः संज्ञा इति कृतः। तैः तत्र तेभ्यः परतः नाम तेभ्यः परे ये वर्तन्ते, नाम तेभ्यः उत्तरतः ये वर्तन्ते तेषां शिष्याः तेभ्यः उक्तः। अतः एतावत्पर्यन्तम् अस्माकं कृते संज्ञा इति व्यवहारः, वृद्धिः, गुणः इति एतेषां शब्दानां कृते अयं व्यवहारः अथवा एषा आख्या, एषा संज्ञा लब्धा वर्तते। नाम इमाः संज्ञाः सन्ति इति। अतः पारम्पर्योपदेशेनैव संज्ञा इति तत्र अर्थः लब्धः। नाम एतेषां संज्ञा इति व्यवहारः लब्धः भवति। तत्र पार्थक्येन संज्ञा इति तु नोक्तम् अथवा अनुवृत्त्यापि न लब्धम् इति कृत्वा संज्ञा इति सूत्रार्थकरणे कथम् उपनिवेशितम् इति तु न शङ्कनीयं। काचित् परम्परा अपि भवति, गुरुपरम्परा अथवा आचार्यपरम्परा अपि भवति। तया परम्परया अपि अस्माभिः केचन विषयाः ज्ञातव्याः भवन्ति। तत्तु अस्माकं वैशिष्ट्यं यत् तत्र सहस्रशः वर्षेभ्यः अपि प्राक् तन्यः परम्पराः अस्माभिः एतावत्पर्यन्तं रक्षिताः सन्ति। भवन्तश्च श्रोतारः तत्र वयं च अध्येतारः सर्वेपि अथवा भवन्तः श्रोतारः सर्वत्र तस्याः परम्परायाः अथवा तस्य पारम्पर्योपदेशस्य उत्तराधिकारिणः भवामः इति निश्चयेन अस्माकं वैशिष्ट्यम् अथवा गौरवस्य कश्चन विषयः भवति। अस्तु। कथयति तदेतदाह नाम एतावत् सर्वम् आलोच्य मनसि कृत्य सूत्रार्थं कथयति। आदैच इत्यादिना मूले पश्यन्तु भूवादयः धातवः इत्यस्य सूत्रार्थं पश्यन्तु। किमुक्तम्? आदैच्च
च वृद्धिसंज्ञः स्यात् अर्थात् आत् ऐच् च वृद्धि तत्र सूत्रार्थकरणसमये समासः नास्ति समासः तु तत्र सूत्रे एव अस्ति आदैच् सूत्रे तु संहितया सन्धिकार्यं कृत्वा लिखितवान् अस्ति तावदेव तत्र तु आत् इति एकं पृथक् पदम् अस्ति ऐच् इति एकं पृथक् पदं वर्तते च इति नाम आत् इति ऐच् इति च एतयोः वृद्धिः इति संज्ञा स्यात् वृद्धिसंज्ञः स्यात् इति वृद्धिसंज्ञा यस्य सः वृद्धिसंज्ञः बहुव्रीहिः वर्तते अस्मिन् पदे अतः संज्ञाशब्दस्तु आकारान्तः स्त्रीलिङ्गे कथं वृद्धिसंज्ञः इत्युच्यते इति चेत् बहुव्रीहिसमासे तावत् लिङ्गान्तरे विद्यमानः शब्दः अन्यपदार्थलिङ्गं गृहीत्वा तत्र लिङ्गान्तरे परिवर्तितं भवति यथा पीतम् अम्बरं यस्य सः पीताम्बरः तत्र अम्बरमिति नपुंसकलिङ्गे परन्तु निष्पन्ने रूपे तु पुल्लिङ्गे श्रवणं भवति एवमेव अत्रापि वृद्धिसंज्ञः स्यात् नाम सः आ इति वर्णः ऐ इति वर्णः औ इति च वर्णः वृद्धिसंज्ञः भवति इति सूत्रार्थः कृतः एवञ्च एतावत् सर्वम् अस्य पृष्ठभूमिभागभूतम् अस्माभिः बुद्धौ सम्यक् तत्र आलोडनीयं भवति ततः परं क्षणाभ्यन्तरे तस्य सूत्रस्य अर्थः बुद्धौ स्फुटः भवति यद्यपि इदं सर्वं सामान्येन उक्त्वापि अग्रे गन्तुं शक्यते स्म भोः आ ऐ औ एते त्रयः वर्णाः भवन्ति एतेषां तत्र वृद्धिः इति संज्ञा भवति समाप्तम् अग्रे गच्छामः परन्तु वयं बालमनोरमा इति व्याख्यानमादाय पठन्तः स्मः इति अपि अस्माभिः स्मर्तव्यं किञ्च व्याख्याने कृताः विचाराः सद्यः कदाचित् भवताम् एवं प्रतीतिः स्यात् अपि कदाचित् भोः अत्र एतावान् कालः एतस्य लघुसूत्रस्य अवगमनाय अपेक्षितः वा इति चेत् न अस्य लाभः तु अग्रे भविष्यति अत्र भवद्भिः कियन्तः विषयाः ज्ञाताः पश्यन्तु पूर्णतया न स्पष्टाश्चेत् श्रुताः अतः तेषाम् इतोपि अग्रे गत्वा अग्रे विषयाणां पठनसमये इतोपि सरलता भविष्यति भवतां व्याकरणम् इतोपि पुनः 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 श्रवणेन सम्यक्तया सुदृढं भवतां बुद्धौ उट्टङ्कितमिव भविष्यति वस्तुतः शास्त्रं तथैव भवति शास्त्रं सकृत् श्रवणेन नायाति शास्त्रं पुनः पुनः श्रोतव्यं भवति पुनः पुनः श्रुत्वा च चिन्तनीयं भवति विचिन्त्य च बुद्धौ धारणीयं भवति ततः परं तिष्ठति अस्तु अतः व्याख्यातुः अपि विशिष्टा शैली अस्ति अयमपि तान् विषयान् स्मारम् अस्माकं बुद्धौ सुदृढान् करिष्यति अस्तु इति वृद्धिरादैच् इति सूत्रस्थः विचारः समाप्तिं गतः अग्रिमं सूत्रं वयम् अधुना प्रविशन्तः स्मः अग्रिमं सूत्रं भवति अदेङ्गुणः इति साक्षात् यथा पदच्छेदः वृद्धिरादैच् इत्यत्र कृतः नाम समासादिविचारः तत्र कृतः तद्वद् अत्रापि वर्तते केचन तत्र नाम जष्ट्वादयः विचाराः अत्र न सन्ति विग्रहादिकं तु अत्रापि तद्वदेव तत्र संज्ञाशब्दः पूर्वम् अस्ति अत्र परतः वर्तते तत्र वृद्धिः इति संज्ञाशब्दं पूर्वं वर्तते अत्र परतः वर्तते तथा लेखितुं ऋषिः स्वतन्त्रः अस्तु अदेङ्गुणः पदद्वयं भवति सूत्रे अदेङ् इति एकं पदं गुणः इति च पदान्तरम् अदेङ् इति प्रथमान्तं पदं गुणः इत्यपि प्रथमान्तं पदम् इति कथयति संज्ञाप्रस्तावात् संज्ञेति लभ्यते तत्र अस्माभिः प्रस्तावशब्दस्य एकः अर्थः पूर्वमुक्तः आसीत् नाम अवसरः संज्ञावसरात् संज्ञा अवसरवशात् अथवा संज्ञाप्रकरणवशात् उपरि उक्तं खलु यत् पारम्पर्योपदेशसिद्धसंज्ञाधिकारः एषः प्रचलति अतः संज्ञायाः प्रस्तावः अत्र वर्तते संज्ञायाः प्रकरणविशेषः वर्तते अतः संज्ञा नाम गुणः अपि काचित् संज्ञा वर्तते इति अर्थः लभ्यते इत्यर्थः अच्च एङ् च अथवा अतु च एङ् च इति समाहारद्वन्द्वः समीचीनं
तदाह अदेङ् चेत्यादिना नाम सूत्रार्थः द्रष्टव्यः। समाहारद्वन्द्वः तथैव यथा अस्माभिः पूर्वं चर्चितः। सूत्रार्थे किमुच्यते? अदेङ् च गुणसंज्ञः स्यात्। अत्रापि पृथक् पृथक् पदद्वयं वर्तते। अत् एङ् च गुणसंज्ञः स्यात्। तत्र समासाभावे संहितायां विवक्षितायाम् अत् इत्यस्य जष्त्वं भवति तावदेव, झलाञ्जषोन्ते इत्यनेन। अतः अदेङ् च अस्य विभज्य वाक्यबोधः कथं कर्तव्यः? अत् एङ् च गुणसंज्ञः स्यात्। तर्हि अत्रापि तपरकरणम् अस्ति एव। तः परः यस्मात् अस्ति सः कः? तात् च परः अत्र कः वर्तते? एङ्। एङ् इति प्रत्याहारः, तत्र वर्णद्वयम् ए ओ। अतः आहत्य कति वर्णाः एते भवन्ति? त्रयः। के? अ ए ओ। एतेषां त्रयाणां वर्णानां का संज्ञा भवति? गुणः इति संज्ञा भवति। एतेषां नाम किं भवति? गुणः इति। समीचीनम्। इति एतावता अदेङ् गुणः इत्यस्य सूत्रस्यापि पठनम् अस्माभिः कृतम्। इदानीम् अन्या काचित् संज्ञा पठनीया। धातुसंज्ञा पठिता, ततः परं क्षन्तव्यः वृद्धिसंज्ञा पठिता, ततः परं गुणसंज्ञा पठिता। अधुना धातुसंज्ञा पठनीया वर्तते। धातुसंज्ञाविषये किं कथयति पश्यन्तु। सूत्रं पठति आदौ व्याख्याता, नाम सूत्रं पठन्तु इति कथयन् अस्ति। सूत्रं कथं वर्तते? भूवादयो धातवः इति। भूवादयः इति अस्ति प्रथमाविभक्तेः बहुवचनं। भूवादि इति मूलशब्दः भवति, इकारान्तः। कः शब्दः? भूवादि इति। आदिशब्दः नित्यपुल्लिङ्गे भवति। समीचीनं। तत्र तस्य प्रथमाविभक्ते बहुवचने, यथा हरिशब्दस्य हारायाः इति भवति खलु, एवं भूवादि इत्यस्य शब्दस्य प्रथमाविभक्तेः बहुवचने भूवादयः इति प्रयोगः भवति, इति पदं भवति। प्रथमाविभक्तेः बहुवचनान्तं पुल्लिङ्गस्थं। द्वितीयं पदं वर्तते धातवः इति चेत् इदं पदमपि पुल्लिङ्गे वर्तते। अपि च वस्तुतः अयं शब्दः पुल्लिङ्गे वर्तते, नाम अत्र विद्यमानः शब्दः पुल्लिङ्गे वर्तते इति वक्तव्यम्। अस्तु, पदं पुल्लिङ्गे वर्तते इत्यपि वक्तुं शक्यते। पदम् इति शब्दः अथवा पदम् इति पदं नपुंसकलिङ्गे भवति, सः विषयः भिन्नः। अस्तु, तर्हि धातवः इत्यत्र मूलशब्दः कः? धातुशब्दः। यथा गुरुशब्दस्य प्रथमाविभक्तेः बहुवचने गुरवः इति भवति किल, तद्वत् धातु इति शब्दस्य प्रथमाविभक्तेः बहुवचने धातवः इति भवति। एवं किल। अतः अयं पदच्छेदः। इदानीं सूत्रार्थः ज्ञातव्यः, परन्तु सूत्रार्थस्य ज्ञानाय अत्र समस्तपदं यद् व्यवहृतं वर्तते, किं भूवादयः, तस्य परिज्ञानम् अत्यन्तम् आवश्यकम्। भूवादयः इत्यस्य पदस्य परिज्ञानात् विना अस्य सूत्रार्थस्य अवगमनम् एव न भवति। अतः अवधानेन भूवादयः इत्यस्य अर्थः बुद्धौ स्थापनीयः। व्याख्याता बोधयन्नस्ति अस्य अर्थम्। किं कथयति? भूश्च वाश्च भुवौ। भूवादयः इत्यस्य विग्रहस्य अयमारम्भः। भूश्च वाश्च भुवौ। समीचीनम्। आदिश्च आदि एवमुच्यते। एवं तत्र भूश्च वाश्च इति प्रकृतेः अनुकरणं कृत्वा पदव्यवहारः क्रियमाणः वर्तते। वस्तुतः भू इत्यत्र कश्चन धातुः एषः।
वाश्च इत्यत्र मूलशब्दः यः वा इति सः कश्चन धातुः एव, परन्तु धातोः निर्देशार्थं तस्य प्रकृतिः या वर्तते। भू इति प्रकृतिः, वा इति प्रकृतिः, तस्य अनुकरणं विधाय तस्य शब्दरूपत्वेन अत्र व्यवहारः क्रियते निर्देशमात्रं। यद्यपि एतेषां रूपाणि तु भवति, भवतः, भवन्ति एवमेव भवन्ति। वा इत्यस्य रूपाणि वाति, वातः, वान्ति एवमेव रूपाणि भवन्ति, समीचीनं। परन्तु निर्देशमात्रार्थम् एतेषां प्रकृतेः अनुकरणं कृत्वा शब्दरूपत्वेन व्यवहारः क्रियते। एतदर्थं प्रकृतिवदनुकरणं भवति इति काचित् परिभाषा अपि अस्माभिः अग्रे पठिष्यते, समीचीनम्। अस्तु, तर्हि भुवौ इत्यस्य आदौ अत्र विग्रहः क्रियते। भूश्च कुतः, कुतः अर्थात् कुतः इत्युक्ते भूवादयः इत्यत्र एकं पदं वर्तते भुवौ, द्वितीयं पदं वर्तते आदि। अनयोः उभयोः कश्चन समासः अत्र अथवा विग्रहः विशिष्टः अत्र वक्ष्यते, अग्रे वक्ष्यते, समीचीनम्। एवञ्च भूश्च वाश्च भुवौ इति उच्यते इति एकः विग्रहः। अग्रे पश्यन्तु, अग्रे किं कथयन्नस्ति। आदिश्च आदिश्च आदि, नाम सूत्रे द्वौ धातू परिगणितौ वर्तेते। कौ तौ, एकः भू इति, अपरः वा इति। अतः तयोः द्वयोः कथनाय अत्र आदौ एवं व्यवहरामः, नाम विग्रहस्य आरम्भावस्थायाम् एवं वदामः भुवौ, समीचीनं। तत्र अपरः शब्दः आदिशब्दः द्विवचनान्तः विवक्षितः विग्रहे। कः सः? आदि इति। आदिः, आदि, आदयः एवं खलु। तत्रापि सः द्विवचनान्तः इति कृत्वा तस्यापि विग्रहः आदौ उच्यते। आदिश्च आदिश्च आदि इति। नाम तत्र भुवौ द्वौ वर्तेते, तौ द्वौ अपि आदीस्तः। नाम भू इत्यपि आदिः वर्तते, वा इत्यपि आदिः वर्तते। अतः एव तयोः कृते आदि इति व्यवहारः क्रियते इत्यर्थः, समीचीनं। तर्हि अत्र विग्रहे कुतः आदि, नाम आदि इति द्वौ शब्दौ, नाम आदि इति एकः शब्दः न, द्वौ शब्दौ गृहीतौ, आदिश्च आदिश्च इति चेत् कथयति अग्रे। किं कथयति? प्रथम आदिशब्दः प्रभृतिवचनः, समीचीनं। नाम नाम आदिश्च आदिश्च इति यदुक्तं तत्र प्रथमः आदिशब्दः सः प्रभृतिवचनः। प्रभृतिः नाम आरम्भः इति, आरम्भवाचकः सः आदिशब्दः, यस्य च अर्थः, यस्य च सम्बन्धः केन सह वर्तते? भू इत्यनेन सह वर्तते। अग्रे कथयति, द्वितीयः आदिशब्दः यः वर्तते सः आदिशब्दः कथयति, द्वितीयस्तु प्रकारवचनः। नाम द्वितीयः आदिशब्दः प्रकारवाचकः वर्तते। प्रथमः आदिशब्दः प्रभृतिवाचकः, द्वितीयः आदिशब्दः प्रकारवाचकः वर्तते। अपि च प्रथमस्य आदिशब्दस्य अन्वयः भू इत्यत्र वर्तते, द्वितीयस्य आदिशब्दस्य अन्वयः वा इत्यत्र वर्तते। अथवा भू इत्यस्य अन्वयः प्रथमे आदिशब्दे वर्तते, द्वितीयस्य वा इत्यस्य अन्वयः द्वितीये आदिशब्दे वर्तते इत्यर्थः। प्रभृतिशब्दः आरम्भार्थे उपयुज्यते इति मया उक्तमेव। प्रकारः नाम तेषां काचित् विधा, नाम एवमेवं धातवः भवन्ति, एवं धातूनाम् एवं रीत्या प्रकाराः भवन्ति। अतः प्रकारवाचकः द्वितीयः आदिशब्दः भवति इत्यर्थः, समीचीनं। ततः अग्रिमः विग्रहः क्रियते। आदौ भुवौ इत्यस्य विग्रहः भवतां कृते बोधितः। भूश्च वाश्च भुवौ, इतरेतरयोगद्वन्द्वः भवति। आदिश्च आदिश्च आदि इत्यत्रापि अत्र एकशेषः भवति। नाम आदिश्च आदिश्च इत्यत्र सरूपाणाम् एकशेष एकविभक्तौ इति अग्रे पठिष्यते अस्माभिः। सरूपौ नाम समानरूपौ वर्तेते अत्र द्वौ शब्दौ, अतः तयोः एकः एव अवशिष्टः भवति। अतः यथा रामश्च रामश्च रामौ इतिवत् आदिश्च आदिश्च आदि एवं रीत्या भवति। अतः अत्र समासः नास्ति, परन्तु समासे प्रवृत्ते एकशेषवृत्तिः वर्तते।
व्याकरणे पञ्चवृत्तयः भवन्ति। कृद्वृत्तिः, तद्धितवृत्तिः, समासवृत्तिः, सनाद्यन्तधातुरूपवृत्तिः, एकशेषवृत्तिश्च। ताः वृत्तयः विस्तरेण अग्रे पठिष्यन्ते, परन्तु तासां वृत्तीनां कृते आधारभूतं यद् वर्तते तदादौ अस्माभिः अवगन्तव्यं वर्तते। अस्तु, कुतः तदुक्तं नाम अत्र एकशेषः कृतः वर्तते, नाम समासः नास्ति अत्र। आदिश्च इत्यत्र समासः न शङ्कनीयः। अत्र एकशेषवृत्तिद्वारा आदिशब्दस्य द्विवचनान्तः प्रयोगः आदि इति प्रयुक्तः वर्तते। तस्य विग्रहः केवलम् अत्र स्पष्टतार्थम् उक्तः। रामौ इति व्यवहरामः, तस्यापि विग्रहः भवति खलु, रामश्च इत्येव। परन्तु समासात् पूर्वमेव तत्र एकशेषवृत्तिः प्रवर्तते, तद् वयम् अग्रे पठिष्यामः। अस्तु, तर्हि भुवौ इत्यस्य विग्रहः दर्शितः, द्विवचनान्तः आदि इति शब्दः वर्तते, तस्यापि विग्रहः दर्शितः। ततः अग्रे उच्यते किं नाम तस्य कस्य सम्बन्धः क्व, अपि च आदिशब्दस्य द्वयोः आदिशब्दयोः तत्र अर्थश्च कः इत्यपि उक्तं। ततः अग्रे इदानीम् उच्यते किं भुवौ आदि येषां ते भुवादयः। कः समासः अत्र? बहुव्रीहिसमासः। भुवौ आदि येषां ते भूवादयः भवन्ति। तत्रापि भू अर्थात् आरम्भे अस्ति येषाम्, अपि च वा प्रकारकाः सन्ति ये यानि शब्दस्वरूपाणि अथवा ये शब्दाः कस्मिंश्चित् पुस्तकविशेषे पठिताः, गणपाठनाम्ना ग्रन्थविशेषे पठिताः, ते भूवादयः भवन्ति। अग्रे कथयति, आहत्य अर्थः कः सूत्रस्य ज्ञातव्यः, तत् कथयन्नस्ति। भूप्रभृतयः नाम भूप्रभृतिः नाम भूः इति आरम्भे अस्ति येषां ते, वा सदृशाश्च, प्रकारशब्दः सादृश्यार्थे, वा सदृशाश्च ये ते धातुसंज्ञकाः भवन्ति इत्यर्थः अत्र लब्धः भवति। नाम तेषां धातुसंज्ञा भवति इति। समीचीनम्। एतादृशः अर्थः नाम अयम् अर्थः, अयं सूत्रस्य अर्थः सरलीकृत्य अस्माकं कृते व्याख्यात्रा उक्तः। तत्र व्याख्याने तु यः अर्थः वर्तते तस्य अर्थस्य अपि अभिप्रायः एषः एव, परन्तु तत्र किञ्चित् शब्दान्तरैः अर्थः उक्तः वर्तते। अपि च कश्चन इतोपि तत्र विशेषः विवक्षितः वर्तते। स च कः विशेषः तदपि अस्माभिः अचिरेण ज्ञास्यते। किं कथयति अग्रे, वाधातुसादृश्यञ्च क्रियावाचकत्वेन इति। नाम उक्तं खलु वा सदृशाः इति, भू आदौ येषां अस्ति तत्तु ज्ञायते, यतः पाणिनेः पञ्चसु ग्रन्थेषु गणपाठाख्यं ग्रन्थं पठामः यदि, तर्हि तत्र तस्मिन् गणे भ्वादयः केचन गणाः पठिताः। तेषां क्षन्तव्यः गणपाठः तु भिन्नः ग्रन्थः वर्तते, धातुपाठः इति वक्तव्यं। यद्यपि धातवः अपि गणशः व्यवह्रियन्ते, सः विषयः भिन्नः, परन्तु तेषां गणपाठः इति नाम न भवति, धातुपाठः इति नाम भवति। सत्यं त्रिपाणिनेः पञ्चसु ग्रन्थेषु धातुपाठः इत्याख्यः यः ग्रन्थः वर्तते, तस्य ग्रन्थस्य यदा वयम् अवलोकनं कुर्मः तदा तत्र सर्वादौ धातुं पश्यामः भू इति, एवं खलु। अपि च तत्र विद्यमानाः ये सन्ति धातवः ते वासदृशाः वर्तन्ते, यद्यपि भू एतदनन्तरं वा इति न पठितं, वा इति धातुः तु पश्चात् गत्वा अग्रे पठितं वर्तते। तत्र भिन्नगणे पठितः वर्तते वा इति धातुः, वाति इति तस्य अर्थः भवति। समीचीनम्। अतः तत् सादृश्यार्थं तत्र स्वीकृतः वर्तते सः धातुः। नाम भू येषाम् आदौ वर्तते, अपि च वा सदृशाः ये सन्ति धातवः, तदेव कथयन्नस्ति अग्रिमायां पङ्क्तौ, वा धातुसादृश्यञ्च क्रियावाचकत्वेन, नाम वा धातोः सादृश्यं यत् स्वीकर्तव्यं तत् क्रियावाचकत्वेन स्वीक्रियते।
अतः तत्र सूत्रार्थः इत्थं भवति। अतः किं कथयति तदाह किमाह इति चेत् मूले पश्यन्तु क्रियावाचिनः क्रियावाचिनः भ्वादयः धातुसंज्ञाः स्युः इति। नाम क्रियावाचिन एव इमे अपेक्षिताः सन्ति इति। कुतः? यतः एतादृशाः केचन शब्दाः क्रियावाचकभिन्नाः अपि दृश्यन्ते इति तत् व्याख्यायां स्पष्टीभविष्यति। तदेव पृच्छन्नस्ति अग्रे, प्रश्नं कुर्वन्नस्ति व्याख्याता। पश्यन्तु, क्रियावाचिनः किं नाम क्रियावाचिनः इति सूत्रार्थः कृतः। अयं सूत्रार्थः कुतः कृतः, किमर्थश्च कृतः, कुतश्च अयम् अर्थः आयातः। कुतः आयातः इति तु गतपङ्क्तौ उक्तं व्याख्याने। किं वाधातुसादृश्यञ्च क्रियावाचकत्वेन अत्र विवक्षितं। कुतः? यतः तत्र धातुपाठे यानि शब्दस्वरूपाणि सन्ति तानि शब्दस्वरूपाणि तत्र भू एध इत्यादीनि तानि क्रियावाचकानि एव अपेक्षितानि सन्ति। तेषां धातुसंज्ञा विहिता वर्तते। एवं खलु, धारयन्ति क्रियाम् इति धातवः एवं रीत्या व्युत्पत्तेः। लुधाय धारणपोषणयोः अत्र औणादिकः तुन् इति प्रत्ययः क्रियते, तस्य तु इति अवशिष्यते। धातुः इति सिद्ध्यति। तर्हि कस्मिन् अर्थे सः धातुः? धातुः इत्यत्र विद्यमानः धातुः धा इति कस्मिन् अर्थे? धारणपोषणयोः। अतः कथं व्युत्पत्तिः उच्यते? धारयन्ति विशिष्टार्थं, धारयन्ति क्रियां यानि शब्दस्वरूपाणि तानि शब्दस्वरूपाणि धातुः इति नाम्ना व्यवह्रियन्ते इत्यर्थः। न, सः विषयः अत्र नोक्तः, भवतां ज्ञानार्थम् उक्तः तावदेव। नाम अत्र तु किम् उच्यमानं वर्तते, नाम वासादृश्यञ्च क्रियावाचकत्वेन, नाम वासादृश्यम् अत्र क्रियावाचकत्वेनैव ग्राह्यम्। अस्मिन् विषये इतोपि अग्रे वक्ष्यते। अतः सद्यः यदि अस्यां पङ्क्तौ इतोपि सन्देहः अस्ति तर्हि प्रतीक्षन्ताम्, अग्रे इतोपि स्पष्टता भविष्यति। किमुच्यते? क्रियावाचिनः किं धातुपाठे, नाम क्रियावाचिनः इति कुतः उच्यमानं वर्तते तत्र कथयति। धातुपाठे या इत्यस्य पाठात्, नाम धातुपाठे या इत्यपि दृश्यते खलु, या प्रापणे इति कश्चन धातुः तत्र दृश्यते। अतः या इत्यस्य पाठात् याः पश्यन्ति इत्यत्र प्रयोगः अस्ति। याः पश्यन्ति इत्यत्र टाबन्त यच्छब्दस्य धातुत्वं मा भूत् इत्येतदर्थं ज्ञायते। यद् इति दकारान्तः कश्चन शब्दः, तस्य स्त्रीलिङ्गे या इति शब्दः भवति, तस्मात् सुप्रत्ययः आयाति, तस्य लुक् भवति, या इत्येव अवशिष्यते, वा न वा? अतः तत्र तादृशस्य शब्दस्वरूपस्यापि यस्य क्रियावाचकत्वं नास्ति, यद् शब्देन निर्मितः टाबन्तः या इति शब्दः क्रियावाचकत्वं न भजते, तस्यापि धातुसंज्ञा यथा न स्यात् तदर्थमत्र क्रियावाचिनः इत्युच्यते। एवं खलु, क्रियावाचकत्वं तु धातुः इत्यस्य शब्दस्य व्युत्पत्तिगतम् अर्थं पुरस्कृत्य अपि सिद्ध्यति, नाम अयम् अर्थः। अपि च वासादृश्यम् अत्र, नाम वा इति धातुः यः सादृश्याय सूत्रे पठितः वर्तते, तेनापि अत्र क्रियावाचकत्वमेव विवक्षितम् इति व्याख्यानात् ज्ञायते। अतः या प्रापणे इति ये इति तत्र प्रापणादिषु अर्थेषु या इत्यादयः शब्दाः ये धातुपाठे पठिताः वर्तन्ते ते क्रियावाचिनः सन्तः एव अस्माभिः धातुत्वेन परिगण्यन्ते। तत्सदृशाः अन्यत्र श्रूयमाणाः सन्ति यद् शब्दस्य तत्र टाबन्ताः शब्दाः याः पश्यन्ति इत्यादिषु अथवा या पश्यति इत्यादिषु तेषां क्रियावाचकत्वाभावे अस्माभिः धातुसंज्ञा न स्वीकर्तुं शक्यते, तेषां तु प्रातिपदिकसंज्ञा एव भवति इति। समीचीनम्। अतः याः पश्यन्ति इत्यत्र टाबन्तस्य शब्दस्यापि धातुत्वं मा भूत्, नाम न भवेत् इति एतदर्थमेव तत्र क्रियावाचिनः इति सूत्रार्थकरणसमये विविधाभिः युक्तिभिः इदम् उच्यते। किं? क्रियावाचिनः भ्वादयः धातुसंज्ञाः स्युः इति।
एवं खलु? अग्रे कथयति यदि एतेषामपि धातुत्वं स्वीकृतं तर्हि का आपत्तिः स्यात्? तद् आपत्तिं कथयन्नस्ति। धातुत्वे हि नाम यदि याः पश्यन्ति इत्यत्र या इत्यस्यापि धातुत्वं स्वीकृतम् अक्रियावाचिनस्यापि अक्रियावाचिनोऽपि तर्हि आतो धातोः इत्याल्लोपः स्यात्। नाम या इत्यस्मात् जस् प्रत्ययः बहुवचने, तत्र आतो धातोः इति एकं सूत्रं, तेन सूत्रेण आकारान्तस्य धातोः आकारस्य लोपः क्रियते। तर्हि याः पश्यन्ति तत्र या शब्दात् जस् प्रत्यये परतः अथवा शस् प्रत्यये परतः तत्र या इत्यस्य धातुत्वं यदि स्वीकृतं तर्हि आतो धातोः इत्यस्य प्रवृत्त्या तत्र विद्यमानः यः आवरणः अस्ति तस्य आवरणस्यापि लोपः स्यात्। अतः य जस् इत्यवस्थायां हल्ङ्यादिना जसः लुक् स्यात्। अवशिष्येत किं य इति व्यञ्जनभूतं यकारम् एव प्राप्नुयाम वयम्। अनिष्टः सः प्रयोगः स्त्रीलिङ्गे तु प्रथमा विभक्तेः एकवचने या इति वा बहुवचने याः इति वा प्रयोगः अपेक्षितः। अतः एतादृशी अव्यवस्था न जायेत, तदर्थं या वा एतादृशानि शब्दस्वरूपाणि तानि एव धातुसंज्ञकानि ग्राह्यानि येषां क्रियावाचित्वं भवति, नान्यथा। समीचीनम्। एवं भूविषये अपि चिन्तयन्तु भवन्तः। भू इति शब्दः तादृशः अपि व्यवह्रियते शब्दरूपत्वेन यस्य क्रियावाचकत्वं न भवति, न वा? यथा भूशब्दः पृथिव्याः अर्थे व्यवह्रियते किल, भूः भुवौ भुवः एवं रीत्या व्यवह्रियते किल। तादृशस्य भूशब्दस्य क्रियावाचकत्वं नास्ति, अतः तस्यापि तत्र धातुत्वं न स्यात्। धातुत्वं यदि तस्य स्यात् तर्हि भिन्नाः समस्याः अपराः तत्र उत्पन्नाः भविष्यन्ति, यथा याः पश्यन्ति इत्यत्र अस्माभिः दृष्टाः। अतः तादृशस्य शब्दस्वरूपस्य धातुत्वं स्वीकर्तुं न शक्यते, परन्तु क्रियावाचकत्वं यस्य वर्तते तादृशस्येव धातुसंज्ञा अस्माभिः स्वीकर्तव्या। समीचीनम्। अग्रे अत्र कश्चन विषयः अस्ति उच्यमानः। किं कथयति? वस्तुतस्तु लक्षणप्रतिपदोक्तपरिभाषया तावन्त यच्छब्दस्यात्र न ग्रहणप्रसक्तिः इति। नाम एका परिभाषा वर्तते, लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति। सा परिभाषा यद्यपि अस्माभिः समासप्रकरणे आन्महतः समानाधिकरणजातीययोः इति सूत्रपठनसमये पठिष्यते, मूले तत्र विस्तरेण पठिष्यते, परन्तु सद्यः अत्र एषा परिभाषा व्याख्यात्रा उपात्ता वर्तते, अतः सामान्येन वदामि, अधिकेन विस्तरेण तु न कथयामि, यतः अस्याः परिभाषायाः अवगमनात् पूर्वं भवद्भिः केचन विषयाः इतोपि अवगन्तव्याः सन्ति। परन्तु अत्र किञ्चित् श्रोष्यन्ति यदि, तर्हि अग्रिमप्रकरणे सन्धिप्रकरणे एतां परिभाषामादाय उञ्चपदे इत्यस्मिन् सूत्रे कश्चन विचारः विधीयते। अतः इदानीमारभ्य एव किञ्चिदत्र बुद्धिं यदि कुर्वन्ति तर्हि सन्धिप्रकरणे सरलता काचित् भविष्यति। सन्धिप्रकरणे इतोपि अस्याः परिभाषायाः तत्र श्रवणेन समासप्रकरणे तु यः कोऽपि क्लेशः अस्याः परिभाषायाः पूर्णतया अवगमने भवतां न भविष्यति। आस्तां वदामि। किं कथयति? वस्तुतस्तु लक्षणप्रतिपदोक्तपरिभाषया तावन्त यच्छब्दस्य अत्र न ग्रहणप्रसक्तिः। एवं खलु? नाम तत्र तावन्तः यः शब्दः अस्ति या इति स्त्रीलिङ्गे, यद् मूलतः कः शब्दः तत्र यद् इति भवति। त्यदादिनामः इत्यनेन दकारस्य स्थाने अकारः विधीयते, पररूपं भवति, य इति लभ्यते। य इत्यस्मात् स्त्रीत्वविवक्षायाम् अकारान्तात् अजाद्यतष्टाप् इत्यनेन टापि सति या इति मूलशब्दः सिद्धः भवति इत्यर्थः। समीचीनम्।
तर्हि किं कथयति वस्तुतस्तु लक्षणप्रतिपदोक्तपरिभाषया तावन्तस्य यद् शब्दस्य अर्थात् यद् शब्दस्य न ग्रहणप्रसक्तिः नाम धातुत्वेन अत्र ग्रहणं न कर्तुं शक्यते तस्य प्रकारान्तरमपि अस्ति किं प्रकारान्तरं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य एव ग्रहणम् इति परिभाषा कश्चन भिन्नः उपायः वर्तते तस्याः परिभाषायाः सामान्येन अर्थं पश्यन्तु लक्षणप्रतिपदोक्तयोः तत्र लक्षणं यद्भवति प्रतिपदोक्तञ्च यद्भवति अनयोः द्वयोः मध्ये लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य एव ग्रहणं भवति शास्त्रीयकार्ये कर्तव्ये प्रतिपदोक्तस्य एव ग्रहणं कुर्मः लक्षणभूतस्य अथवा लाक्षणिकस्य ग्रहणं न कुर्मः अत्र लक्षणम् इत्यनेन किं ग्राह्यमिति चेत् सूत्रैः यद् निष्पन्नं भवति सूत्रैः सर्वां प्रक्रियां निष्पाद्य यस्य शब्दस्य सिद्धिः कृता भवति तदत्र लक्षणम् इति नाम्ना व्यवह्रियते यथा याः पश्यन्ति इत्यत्र यद् इति शब्दः समीचीनं यद् इति शब्दः नाम याः पश्यन्ति इत्यत्र या इति शब्दः अथवा याः इति यत् पदं वर्तते तद् सूत्राणां प्रवृत्त्या सिद्धं वर्तते तत्रादौ यद् इति प्रातिपदिकं स्वीकृतं तस्य दकारस्य अकारविधानार्थं तत्र त्यदादिनामः इति सूत्रं स्वीकृतं पुनः तत्र अतोगुणेत्यनेन पररूपं कृतं पुनः या इति साधितं पुनः टाप् आगतः पुनः तत्र या इति शब्दस्य सिद्धिः जाता स्त्रीलिङ्गे एवं चेत् सूत्रैः यः या शब्दः साधितः सः लाक्षणिकः अथवा लक्षणभूतः धातुपाठे तु साक्षात् यः या इति शब्दः पठितः या प्रापणे इत्यस्मिन् अर्थे तस्य निर्माणाय तु यत्किमपि सूत्रं न स्वीकृतम् आचार्येण अथवा यस्य कस्यापि सूत्रस्य प्रवृत्तिः तत्र न जाता साक्षात् पठितं या इति परन्तु स्त्रीलिङ्गे व्यवह्रियमाणस्य या शब्दस्य निर्माणाय तु बहूनि सूत्राणि प्रयुक्तानि अतः बहुभिः सूत्रैः सिद्धं यद्भवति तद्भवति लाक्षणिकम् अथवा लक्षणभूतम् अथवा लक्षणम् इत्येव साक्षात् यत् पठितं यस्य निर्माणार्थं सूत्राणाम् अपेक्षा एव न कृता साक्षात् पाठः कृतः या प्रापणे इति धातुपाठे तत्प्रतिपदोक्तं पदं पदं प्रति प्रतिपदं प्रतिपदत्वेन उक्तं प्रतिपदोक्तम् इति विशेषेण यद्यपि अग्रेपि अस्य रूपसिद्धिः विषये वयं नाम पदपरिचयपूर्वकम् एतां परिभाषां तु समासप्रकरणे एव पठिष्यामः सद्यः अस्य सामान्यम् अर्थं बुद्धौ स्थापयन्तु सामान्यम् अर्थं बुद्धौ संस्थाप्य विशेषम् अवगच्छन्तु तर्हि लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणं तर्हि अत्र अस्माभिः किं शास्त्रीयं कार्यं क्रियमाणं वर्तते धातुसंज्ञा क्रियमाणा वर्तते तर्हि धातुसंज्ञायां कर्तव्यायां लक्षणभूतस्य या इति शब्दस्य ग्रहणं न करिष्यते अपि तु प्रतिपदोक्तभूतः धातुपाठे साक्षात् पठितः या इति शब्दः तस्य एव ग्रहणं करिष्यते इति कृत्वा लक्षणैः सम्पन्नः या शब्दस्तु स्वयमेव निवृत्तः खलु भवति भोः धातुपाठे उक्तः प्रतिपदोक्तः या इति शब्दः एव अत्र गृहीतः भविष्यति भोः अतः या इत्यादीनां वारणाय तत्र क्रियावाचिनः इति पदं पठनीयम् इति भवता यदुच्यते तत्कुतः इति आक्षिप्यमाणम् अस्ति वस्तुतः एवं खलु अयमाशयः अस्याः पङ्क्तेः वस्तुतस्तु लक्षणप्रतिपदोक्तपरिभाषया तावन्त यच्छब्दस्य अत्र न ग्रहणप्रसक्तिः इति नाम तस्य तु अनया परिभाषया एव निवृत्तिः भवति तर्हि क्रियावाचिनः इति कुतः उच्यमानं वर्तते तदर्थम् अन्यत् प्रयोजनं कथयन् अस्ति अग्रिमां पङ्क्तिं पठित्वा तज्ज्ञास्यते किं कथयति क्रियावाचिनः इति तु वा शब्दस्य विकल्पार्थस्य निपातस्य धातुत्वनिवृत्त्यर्थम् एवं खलु नाम वा इति शब्दः वर्तते निपातभूतः सः उभयथापि प्रतिपदोक्तः एव
एवं खलु चादिगणे वा क्वचिद् वा तस्य वा एवं साक्षात् पाठः कृतः सूत्रैः सिद्धिः न कृता यथा याः पश्यन्ति इत्यत्र या शब्दः साध्यते तद्वत् तस्य सिद्धिः नास्ति सः क्वचिद् चादिगणे अव्ययत्वसम्पादनाय वा इत्यनेन न विकल्पत्वेन तत्र तस्य अव्ययत्वेन पाठः साक्षात् वा इत्येवमेव कृतः किञ्च धातुपाठे अपि तद्वदेव तस्य प्रतिपदोक्तत्वेनैव पाठः वर्तते वा गतिगन्धनयोः इति वा इति विकल्पार्थे अव्ययम् इति साक्षात् अव्ययप्रकरणे अपि पठितं धातुपाठे अपि वा एवं रीत्या प्रतिपदोक्तत्वेनैव पाठः कृतः अस्य तर्हि इदानीं तु प्रतिपदोक्तस्य एव उभयत्र नाम उभयत्रापि प्रतिपदोक्तत्वेनैव विद्यमानत्वात् धातुसंज्ञा स्यात् अतः तत्र उच्यते क्रियावाचिनः इति अतः पङ्क्तिं पुनः पश्यन्तु क्रियावाचिनः इति तु वा शब्दस्य विकल्पार्थस्य निपातस्य धातुनिवृत्त्यर्थं धातुत्वनिवृत्त्यर्थं धातुपाठे वा इत्यस्य पाठात् अतः तत्र क्रियावाचिनः इत्युच्यते वा इति अव्ययभूतं यद् वर्तते तस्य तु क्रियावाचकत्वं नास्ति खलु आम् धातुपाठे यः वा इति प्रतिपदोक्तः उक्तः तस्य क्रियावाचकत्वं वर्तते इत्यर्थः समीचीनम् अतः तत्र कथयति नाम अतः तत्र क्रियावाचिनः इति अर्थः क्रियते इत्यर्थः अग्रे कथयति वा गतिगन्धनयोः या प्रापणे इत्यर्थनिर्देशस्य आधुनिकत्वात् इति नाम वा गतिगन्धनयोः नाम गतिगन्धनयोः इति यः अर्थः कृतः वर्तते अपि च या प्रापणे इति तत्र प्रापणे इति यः निर्देशः कृतः वर्तते सः तु आधुनिकः वर्तते इति सः निर्देशः सर्वथापि पाणिनिना कृतः इति नास्ति धातुपाठे धातुनिर्देशः यः कृतः वर्तते सः धातुनिर्देशः तत्र तद् अनन्तरं विद्यमानैः आचार्यैः कृतः वर्तते नाम तस्य आधुनिकत्वं वर्तते सः धातोः सः अर्थः यथावत् पाणिनिना तथैव उक्तः इति नास्ति आम् क्वचित् पाणिनिना केचन अर्थाः उक्ताः अपि सन्ति तत् सूत्राणि पठित्वा ज्ञास्यते क्वचित् धातूनाम् अर्थाः साक्षात् पाणिनिना सूत्रमाध्यमेन उक्ताः वर्तन्ते एवं खलु अतः सर्वेषामपि निर्देशाः तत्र पाणिनिना एव कृताः सन्ति इति नास्ति तेषाम् आधुनिकत्वं वर्तते नाम प्रयोगं दृष्ट्वा आधुनिकैः अथवा पाणिनेः उत्तरतः विद्यमानैः तच्छिष्यैः वा अथवा अन्यैः आचार्यैः प्रयोगान् दृष्ट्वा नाम अस्मिन् प्रयोगे अयं धातुः व्यवहृतः इति तस्य अर्थः कृतः वर्तते इति अतः नाम अस्याः पङ्क्तेः स्वारस्यं किम् अस्ति तदवगच्छन्तु वागतिगन्धनयोः या प्रापणे इत्यर्थनिर्देशस्य आधुनिकत्वात् इति यदुच्यमानं वर्तते तस्य कः अभिप्रायः नाम अत्र कश्चन कथयेत् भोः तत्र या प्रापणे इति उक्तम् अस्ति अर्थनिर्देशः कृतः वर्तते अथवा वाग्गतिगन्धनयोः इत्येवं रीत्या तत्र अर्थनिर्देशः कृतः वर्तते अतः तमर्थनिर्देशं विधाय स्वयमेव अत्र पार्थक्यं भवति नाम वा इति अव्ययं न ग्राह्यं परन्तु प्रापणार्थः वा इत्येव ग्राह्यः अतः क्रियावाचिनः इत्यस्य का अपेक्षा इत्युच्यते तर्हि तत्र उच्यते एतया पङ्क्त्या व्याख्यात्रा इदं विवक्ष्यते भोः अयं धातुपाठनिर्देशस्तु आधुनिकः पाणिनिना न कृतः परन्तु केषाञ्चन एव कृतः तदपि सूत्रमाध्यमेन कृतः सूत्रमाध्यमेन कथं कृतः तदग्रे ज्ञास्यते एवं खलु यथा तत्र सद्यः उदाहरणं न स्मरन् अस्मि परन्तु तादृशानि सूत्राणि अग्रे आगमिष्यन्ति यथा केषाञ्चन धातूनाम् अर्थाः तत्र सूत्रे एव उक्ताः वर्तन्ते सूत्रमाध्यमेन उक्ताः भवन्ति तत्र आत्मनेपद परस्मैपदप्रकरणे अथवा आत्मनेपदप्रकरणे तादृशाः धातवः बहवः अस्माभिः द्रष्टुं शक्यन्ते यथा तत्र
विपराभ्यां जेः इति न अपरं किमपि स्मरामि। यथा एतदस्ति खलु, एतद् प्रथमाध्यायस्य तृतीयपादे एव पठ्यते, भुजो नवने इति सूत्रमस्ति एकं। भुजः अनवने, अनवनं नाम तत्र पालनं, अनवनं भवति भुजो नवने, नाम पालनम् इत्यर्थः। एवं खलु सूत्रं कथं, भुजः अनवने इति। अनवनं नाम अपालनम् इति, पालनं न अनवनम्, अवनं पालनं भवति, अनवनम् अपालनं नाम पालनभिन्नार्थे भुजधातुः तत्र आत्मनेपदत्वं भजते। तर्हि पालनभिन्नार्थः कः भवति, खादनार्थः, भक्षणार्थः भवति। अतः सः भुङ्क्ते नाम भोजनं करोति इत्यर्थः अस्माभिः अवगम्यते। तर्हि अस्मिन् सूत्रे अनवनार्थद्वारा किं तत्र विवक्षितं, किं ध्वनितं पाणिनिना, नाम भुजधातोः अनवनार्थोऽपि भवति, नाम अपालनार्थोऽपि भवति। तर्हि पालनस्य निषेधः कृतः नाम पालनार्थोऽपि भवति इति। अतः केषाञ्चन धातूनाम् एवं सूत्रमाध्यमेन पाणिनिना अर्थनिर्देशः अपि कृतः वर्तते, परन्तु सर्वस्य तु न कृतः वर्तते। या प्रापणे वागतिगन्धनयोः इत्यादिनिर्देशस्तु आधुनिकैः कृतः वर्तते इत्यर्थः। अतः नाम यथा वा इति शब्दः तत्र अव्ययत्वेन पठितः प्रतिपदोक्तः, तद्वदेव सः वा इति शब्दः धातुपाठेऽपि वर्तते प्रतिपदोक्तः। अतः अनयोः द्वयोः अपि प्रतिपदोक्तयोः ग्रहणे सति धातुत्वं स्यात्, परन्तु तथा न भवतु। क्रियावाचकत्वं यः भजते तस्य एव वा शब्दस्य धातुत्वं स्यात्, अव्ययवाचकस्य वा शब्दस्य तु धातुत्वं न स्यात् इति एतदर्थं तत्र क्रियावाचिनः इत्युच्यते। एवं खलु। इतः अग्रे वयम् अग्रिमपाठे पठिष्यामः। भुवादयः धातवः इत्यस्य व्याख्यानस्य द्वित्राः पङ्क्तयः विशिष्टाः वर्तन्ते, तासां व्याख्यानं नाम तत्रापि विशिष्टः विचारः वर्तते। तान् विचारान् वयम् अग्रिमपाठे पठामः इति एतावत् अत्र अद्यतनपाठः अत्रैव उपसंह्रियते, मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च 29 पाठः अथवा 39 पाठः अस्य प्रकरणस्य समाप्तिम् एति अत्रैव वयम् उपसंहरामः। सर्वेभ्यः श्रोतृभ्यः नमः।